ततः स प्रेतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतं न्यवेशयत्। वसिष्ठो वामदेवश्च जाबालिरतकाश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तदा अभ्यषिञ्चन्नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा ऋत्विग्भिः ब्राह्मणैः पूर्वं कन्याभिः मन्त्रिभिस्तदा योदैश्चैवाभ्यषिञ्चन्स्ते सम्प्रहृष्टाः सनैगमैः सर्वौषधिरसैर्दिव्यैः दैवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः छत्रं तु तस्य जग्राह शत्रुघ्नः पाण्डुरं शुभं श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः मालां ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददौ वायुः वासवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ददौ शक्रप्रचोदितः प्रजगुर्देव गन्धर्वाः ननृतुश्चाप्सरो गणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवुराघवोत्सवे सहस्रशतमश्वानां धेनूनां च गवां तथा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः 30 कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्करश्मिप्रतीकाशां काञ्चनीं मणिविग्रहं सुग्रीवाय स्रजं दिव्यां प्रायच्छन्मनुजर्षभः वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमान् अङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ रामः चन्द्ररश्मिसमप्रभम् अरजे वाससि दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठात् हारं जनकनन्दिनी अवैक्षत हरिं सर्वान् भर्तारं च मुहुर्मुहुः तामिङ्गितघ्नः सम्प्रेक्ष्य बभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनी पौरुषं विक्रमो बुद्धिः यस्मिन्नेतानि सर्वशः ददौ सा वायुपुत्राय तं हारमसिते क्षणा हनुमांस्तेन हारेण सुशुभे वानरर्षभः चन्द्रांशु च गौरेण श्वेताभ्रेण यदाचलः ततो द्विविधमैन्दाभ्यां नीलाय च परं तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्ववानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यदार्हं प्रतिपूजिताः विभीषणोऽध सुग्रीवो हनुमान् जाम्बवांस्तदा सर्ववानरमुख्याश्च रामेणाक्लिष्टकर्मणा यदार्हं पूजिता सर्वैः कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथागतं दृष्ट्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः सराज्यमखिलं शासन्निहतारिर्महायशाः राघवः परमोदारः शशास परया मुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः आतिष्ठ धर्मज्ञमया सहेमं गां पूर्वराजाद्युषितं बलेन तुल्यं मया त्वं पितृभिः धृताय तां यौवराज्ये धुरमुद्वहस्व सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरुपैति योगं नियुज्यमानोऽपि च यौवराज्ये ततोऽभ्यषिञ्चद्भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां वाजपेयेन चासकृत् अन्यैश्च विविधैर्यज्ञैः अयजत्पार्थिवर्षभः राज्यं 10 प्राप्य वर्षाणि राघवः शताश्वमेधानाजहरे सदस्वान् भूरि दक्षिणान् आजानुलम्बबाहुः स महास्कन्दः प्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत् राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः ससुहृत् ज्ञातिबान्धवः
सपर्यदेवन् विधवा न च व्याळकृतं भयं न व्याधिजं भयं वापि रामे राज्यं प्रशासति निर्दस्युरभवल्लोको नानर्थः कञ्चिदस्पृशत् न च स्म वृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वं मुदितमेवासीत् सर्वो धर्मपरोऽभवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानाम भवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति नित्यपुष्पा नित्यफला तरवः स्कन्दविस्तृताः काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः आसन् प्रजाधर्मरता रामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धर्म्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं यः पठेत् शृणुयाल्लोके नरः पापाद्विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनं महीं विजयते राजा रिपुंश्चाप्यधितिष्ठति राघवेण यथा माता सुमित्रा लक्ष्मणेन च भरतेनैव कैकेयी जीवपुत्रास्तदा स्त्रियः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यम् आर्षं वाल्मीकिना कृतं श्रद्दधानो जितक्रोधो दुर्गाण्यतितरत्यसौ समागम्य प्रवासान्ते लभते चापि बान्धवैः प्रार्थितांश्च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वतां विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेत महीं राजा प्रवासी स्वस्तिमान् व्रजेत् स्त्रियो रसज्वलाः श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयन्श्च पठेन्श्चेमम् इतिहासं पुरातनं सर्वपापात् प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं श्रोतव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृत्स्नं शृण्वतः पठतः सदा प्रीयते सततं रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुः हरिर्नारायणः प्रभुः साक्षाद् रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भुवि चार्थसिद्धिम् आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करमृद्धिकामैः एवमेतत् पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरत विस्रब्धं बलं विष्णोः प्रवर्धतां देवाश्च सर्वे तुष्यन्ति श्रवणात् ग्रहणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तदा भक्त्या रामस्य ये चेमां संहितं ऋषिणा कृतां लेखयन्तीह च नराः तेषां वासः त्रिविष्टपे इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे श्रीरामपट्टाभिषेको नाम अन्तिमः सर्गः।